श्रीगुरुभ्यो नमः। सवेश्मजालं बलवान् ददर्श व्यासक्तवैडूर्यसुवर्णजालं यदा महत्प्राहृषिमेघजालं विद्युत्पिनद्धं सविहङ्गजालं सवेश्मजालं बलवान् ददर्श व्यासक्तवैडूर्यसुवर्णजालं यदा महत्प्राहुषिमेघजालं विद्युत्पिनद्धं सविहङ्गजालम् निवेशनानां विविधाश्च शालाः प्रधानशङ्कायुधचापशालाः मनोहरश्चापि पुनर्विशालाः ददर्शवेस्मादृशु चन्द्रचालाः गृहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबलार्जितानि तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि ततो ददर्शोच्युतमेघरूपं मनोहरं काञ्चनचारुरूपम् रक्षोदीपस्यात्मबलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपं महीतले स्वर्गमिव प्रकीर्णं श्रियाज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारीप्रवेकैरिव दीप्यमानं तटिद्भिरम्बोदवदच्यमानम् हंसप्रवेकैरिव वाह्यमानं श्रियायुतं खे सुकृतां विमानम् यदा नगाग्रं बहुधातु चित्रं यदा नभश्चग्रहचन्द्रचित्रं ददर्शयुक्तीकृतमेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृता पर्वतराजिपूर्णा शैलाकृता वृक्षवितानपूर्णाः वृक्षाकृता पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णं कृतानि वेश्मानि च पाण्डुराणि तदा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि तदा वनानि पुष्पाह्वयं नाम विराजमानं रत्नप्रभाभिश्च विवर्धमानम् वेश्मोत्तमानामपि चोच्यमानं महाकपिस्तत्र महाविमानं कृताश्च वैडूर्यमया विहङ्गाः रूप्यप्रवालैश्च तदा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गाः जित्यानुरूपास्तुरगासुवाङ्गाः प्रवालजाम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्ति पक्षाः कृता विहङ्गाः सुमुखाः सुपक्षाः नियुज्यमानास्तु गजासु हस्ताः सकेशराच्चोपफलपत्रहस्ताः बभूव देवी च कृता सुहस्ता लक्ष्मीस्तदा पद्मिनी पद्महस्ता इतीव तद्गृहमभिगम्य शोभनं सविस्मयो नगमिव चारुशोभनं पुनश्च तत्परमसुगन्धिसुन्दरं हिमात्यये नगमिव चारुकन्दरं ततः सतां कपिरभिपत्यपूजितां चरन्पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुतां सुपूजितां सुदुःखितः पतिगुणवेगनिर्जितां ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदति दुःखितं मनः सुचक्षुप्रविचरतो महात्मनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे सप्तमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भव।
स तस्य मध्यभवनस्य संस्थितं महद्विमानं बहुरत्नचित्रितं प्रतप्तजाम्बूनलजालकृत्रिमं ददर्श वीरपवनात्मजः कपिः तदप्रमेया प्रतिकारकृत्रिमं कृतं स्वयं स्वादिति विश्वकर्मणा दिवङ्गतं वायुपते प्रतिष्ठितं यराजतादित्यपदस्य लक्ष्मवतु न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महार्हरत्नवतु न ते विशेषा नियता सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवतु तपःसमादानपरक्रमादितं मनःसमादानविचारचारिणम् अनेकसंस्थानविशेषनिर्मितं ततस्ततस्तुल्यविशेषदर्शनं मनःसमादाय तु शीघ्रगामिनं दुरावरं मारुततुल्यगामिनं महात्मनां पुण्यकृतां महद्दिनां यशस्विनामग्र्यमुदामिवालयम् विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यं कुण्डलशोभितानना महासना व्योमचरा निशाचराः विवृत्तविध्वस्तविशाललोचना महाजवाज्भूतगणाः सहस्रशः वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव तस्यालयवरिष्ठस्य मध्ये विपुलमायतं ददर्श भुवनश्रेष्ठं हनुमान् मारुतात्मजः तस्यालयवरिष्ठस्य मध्ये विपुलमायतं ददर्श भुवनश्रेष्ठं हनुमान् मारुतात्मजः अर्धयोजनविस्तीर्णमायतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलं मार्गमानस्तु वैदेहीं सीतामायतलोचनां सर्वतः परिचक्राम हनुमानरिसूदनः उत्तमं राक्षसावासं हनुमानवलोकयन् आससादातलक्ष्मीवान् राक्षसेन्द्रनिवेशनं चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तदैव च परिक्षिप्तमसंवादं रक्ष्यमाणमुदायुधैः राक्षसेभिश्च पत्नीभिः रावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतं तन्नक्रमकराकीर्णं तिमिङ्गिलजशाकुलं वायुवेगसमाधूतं पन्नगैरिव सागरं तन्नक्रमकराकीर्णं तिमिङ्गिलजशाकुलं वायुवेगसमाधूतं पन्नगैरिव सागरं या हि वै श्रवणे लक्ष्मीर्या चेन्द्रे हरिवाहने सा रावणगृहे सर्वा नित्यमेवानपायिनी या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा बुद्धिरक्षो गृहेष्विह तस्य हर्म्यस्य मध्यस्थं वेश्म चान्यत् सुनिर्मितं बहुनिर्यूहसङ्कीर्णं ददर्श पवनात्मजः ब्रह्मणोऽर्धे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितं
परेण तपसा लेभे यत्कुबेरपितामहात् कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः इहा मृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया मेरुमन्धरसङ्काशैरुल्लिकद्भिरिवाम्बरम् कूटागारैः शुभाकारैः सर्वतः समलङ्कृतम् ज्वलनार्कप्रतीकासं सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तं चारुप्रवरवेदिकं जालवातायनैर्युक्तं काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकं विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्थलेनाभिविराजितं चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तमादित्यतरुणोपमम् कूटागारैर्वाराकारैर्विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यमारुरोहमहाकपिः तत्रस्थः सतदा गन्धं पानभक्ष्यान्नसम्भवम् दिव्यं सम्मूर्च्छितं जिग्रद्रूपवन्तमिवानिलं सगन्धस्थं महासत्त्वं बन्धुर्बन्धुमिवोत्तमम् इत हेहीत्युवाचेव तत्र यत्र स रावणः ततस्तां प्रस्थितश्यालां ददर्श महतीं शुभां रावणस्य मनः कान्तामिव वरस्त्रियं मणिसोपानविकृतां हेमजालविराजितां स्फाटिकैरावृततलां दन्तान्तरितरूपिकां मुक्ताभिश्च प्रवालैश्च रूप्यचामीकरैरपि विभूषितां मणिस्तम्भैः सुबुहं स्तब्धभूषिताम् समैरुजुभिरच्युच्चैः समन्तास्सु विभूषितैः स्तम्भैः पक्षैरिवात्युच्चैर्दिवं सम्प्रस्थितामिव महत्या कुतयास्तीर्णां पृथिवी लक्षणाङ्कया पृथिवीमिव विस्तीर्णां सराष्ट्रगुहमालिनीं नादितां मत्तविहगैर्दिव्यगन्धादिवासितां पराध्यास्तरणोपेतां रक्षोधिपनिषेवितां धूम्रामगरुधूपेन विमलां हंसपाण्डुरां चित्रां पुष्पोपहारेण कल्माषीमिव सुप्रभां मनःसंह्लादजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियःसञ्जननीमिव इन्द्रियाणीन्द्रियार्थैश्च पञ्चविरुत्तमैः तर्पयामास मातेव तदा रावणपालितां स्वर्गोऽयं देवलोकोऽयमिन्दस्येयं पुरी भवेत् सिद्धिर्येयं परा हि स्यादित्यमन्यत मारुतिः प्रध्यायत इवापश्यत् प्रदीपांस्तत्र काञ्चनां धूर्तानिव महादूरैर्देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अच्छिर्विभूषणानां च प्रदीप्तेत्यभ्यमन्यत ततो पश्यत्कुतासीनं नानावर्णाम्बरस्रजं सहस्रं वरनानी नारीणां नानावेशविभूषितं परिवृत्तेर्धरात्रे तु पाणनिद्रावसङ्गतं क्रीडित्वोपरतं रात्रौ शुष्पावबलवत्तदा तत्प्रसुप्तं विरुरुचे निःशब्दान्तरभूषणं
निःशब्दहं सभ्रमरं यदा पद्मवनं महत् तासां संवृतदन्तानि मीलिताक्षानि मारुतिः अपश्यत्पद्मगन्धीनि वदनानि सुयोषितां प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बभुस्तदा रात्राविव बभुस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव पुल्लानि प्रार्थयन्ति पुनः पुनः इति चामन्यतः श्रीमानुपपत्या महाकपिः मेनेहि गुणतस्तानि समानि सलिलोद्भवैः सा तस्य सुशुभे शाला ताभिस्त्रीभिर्विराजिता शारदेव प्रसन्नाद्यौ ताराभिरभिशोभिता स च ताभिः सुशुभे राक्षसाधिपः यदा ह्युडुपतिः श्रीमांस्ताराभिरभिसंवृतः याश्च वन्तेऽम्बरात्ताराः पुण्यशेषसमावृताः इमास्ताः सङ्गता कृत्स्ना इति मेने हरिस्तदा तारानामिव सुव्यक्तं महतीनां सुभार्चिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषितां व्यावृत्तगुरुपीनस्रक्प्रकीर्णवरभूषणाः पानाव्यायामकालेषु निद्रापहृतचेतसः व्यावृत्ततिलकाश्चित् पार्श्वे गलितहाराश्च काश्चित् परमयोषितः मुक्ताहारावुताश्चान्याः काश्चिद्विस्रस्तवाससः व्याविद्धरशनादामा किशोर्य इव वाहिताः सुकुण्डलधराश्चान्या विच्छिन्नमुदितस्रजः गजेन्द्रमुदिता पुल्ला लता इव महावने चन्द्रांशुकिरणाभाश्च हारा कासाञ्चिदुत्कटाः हंसा इव बभुः सुप्ताः स्तनमध्येषु योषिताम् अपरासां च वैडूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इवाभवन् हंसकारण्डवाकीर्णाश्चक्रवाकोपशोभिताः आपगायवतारेजुर्जगणैः पुलिनैरिव किङ्किणीजालसङ्कोशास्ताहैम विपुलाम्बुजाः भावग्राहाय च स्थिराः सुप्ता नद्यैवा बभुः मधुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीवां शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चिन्मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां व्यादूयन्ते पुनः पुनः तापताकायुवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णस्सुवर्णानां वक्त्रमूलेषु रेजिरे ववल्गुश्चात्रकासाञ्चित्कुण्डलानि शुभार्चिषां मुखमारुतसंसर्गान् मन्दं मन्दं सुयोषितां शर्करासवगन्धैश्च प्रकृत्या सुरभिः सुखः तासां वदननिःश्वासः शिसेवे रावणं तदा रावणानानशङ्काश्च काञ्चिद्रावणयोषितः मुखानि स्म सपत्नैनामुपजग्रन् पुनः पुनः अत्यर्धं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्रा सुपत्नीनां प्रियमेवाचरंस्तदा बाहूनुपनिदायान्याः पारिहार्य विभूषितान् अंशुकानि च रम्यानि प्रमादास्तत्र शिशिरे अन्या वक्षसि चान्यस्यास्तस्या काचित् पुनर्भुजम्
अपरात्वं कमन्यस्यास्तस्याश्चाप्यपरा भुजौ ऊरुपार्श्वकटिपृष्ठमन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणाः सुमध्यमाः एकीकृतभुजाः सर्वाः सुषुवस्तत्र योषितः अन्योन्यभुजसूत्रेण स्त्रीमालाघृदिता हि सा मालेव घृदिता सूत्रे सुषुभे मत्तषट्पदा लतानां माधवे मासि पुल्लानां वायुसेवनात् अन्योन्यमालाघृदितं संसक्तकुसुमोच्चयम् व्यतिवेष्टितसस्कन्दमन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत् उचितेष्वपि सुव्यक्तं न तासां योषितां तदा विवेकस्यक्य आदातुं भूषणाङ्गाम्बरस्रजां रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रैक्षन्ता निमिषाविवां राजर्षिपितृदैत्यानां गन्धर्वाणां च योषितः राक्षसानां च या कन्या तस्य कामवशङ्गताः युद्धकामेन ताः सर्वा रावणेन हृताः स्त्रियः समदामदनेनैव मोहिताः काश्चिदागताः न तत्र काश्चित् प्रमदा प्रहस्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वां विना वरार्हां जनकात्मजान्तां न चाकुलीना न च हीनरूपा नादक्षिणानुपचारयुक्ताः नादक्षिणानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदि सृषी राघवधर्मपत्नी इमा यदा राक्षसराजभार्याः सुजातमस्येति हि साधुबुद्धेः पुनश्च शोचन्त यदार्थरूपो ध्रुवं विशिष्टा गुणतो हि सीता अदायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म पुनश्च शोचन्त यदार्थरूपो ध्रुवं विशिष्टा गुणतो हि सीता अदायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे नवमः सर्गः। आपदमभर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनं। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनं। दान्तकाञ्चनचित्राङ्गैर्वयुडैर्यश्च वरासनैः महार्हास्तरुणोपेतैरुपपन्नं महाधनैः तस्य चैकतमे देशे सोऽग्रमाला विभूषितं। ददर्श पाण्डुरं चित्तं ताराधिपतिसन्निभं जातरूपपरिक्षिप्तं चित्रभानुसमप्रभम् अशोकमाला विततं ददर्श पद्मासनं। वालव्यजनहस्ताभिर्विज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितं परमास्तरणास्तेर्नमाविकाजिनसंवृतं दामभिर्वरमाल्याणां समन्तादुपशोभितं। तस्मिन् जीमूतसङ्काशं प्रदीप्तोत्तमकुण्डलं
लोहिताक्षं महाबाहुं महारजतवाससं लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तविवाकाशे तोयदं सटतिद्घनं तोयदं सतटिद्घनं सन्ध्यारक्तविवाकाशे तोयदं सतटिद्घनं वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणं सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरं क्रीडित्वोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावहं पीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीर्यं प्रसुप्तं राक्षसाधिपं निःश्वसन्तं यदा नागं रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोपासत्पत्सुवीतवत् अदारोहणमासाद्य वेदिकान्तरमाश्रितः सुप्तं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतस्य यनोत्तमं गन्धहस्तिनि संविष्टे यदा प्रस्रवणं महत् काञ्चनाङ्गदनद्धौ च ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावतविषाणाग्रैरापीडिनकृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरीक्षतौ पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनकाङ्गुष्टौ स्वङ्गुलीयकलक्षितौ संहतौ परिगाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ शशक्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन पराध्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्वदेवदानवराविणौ ददर्श स कपिस्तस्य बाहुशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काचः शृङ्गाभ्यामिव मन्दरः चूतपुन्नागसुरभिर्वकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरःसरः तस्य राक्षससिंहस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहं मुक्तामणिविचित्रेण काञ्चनेन विराजितं मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननं रक्तचन्दनदिग्धेन तदाहारेण शोभिना पीनायतविशालेन वक्षसा विविराजितं पाण्डरेणापविद्धेन क्षौमेन क्षदते क्षणं महार्ह्येन सुसंवीतं पीतेनोत्तमवाससा मासराशिप्रतीकाशं निःश्वसन्तं भुजङ्गवतु गाङ्गे महति तोयान्ते प्रसुप्तमिव कुञ्जरं चतुर्भिः काञ्चनैर्दीपैर्दीप्यमानचतुर्दिशं प्रकाशीकृतसर्वाङ्गं मेघं व्युद्युद्गणैरिव पादमूलगताश्चापि ददर्श सुमहात्मनः पत्नीः सप्रियभार्यस्य तस्य रक्षपतेर्गृहे शशिप्रकाशवदनाश्चारुकुण्डलभूषितः अम्लानमाल्याभरणा ददर्श हरियूधपः नुत्तवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः वराभरणदारिण्यो निषन्ना ददृशे हरिः
वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषितां ददर्शतापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराजविमानन्तन्नवस्तारागणैरिव मुदव्यायामविखिन्नस्ता राक्षसेन्द्रस्य योषितः तेषु तेष्ववकाशेषु प्रसुप्तास्ततनुमध्यमाः अङ्गहारैस्तदैवान्या कोमलैर्नृत्तशालिनी विन्यस्तशुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनी पोतमाश्रिता अन्या कक्षगतेनैव मड्डुकेनासिते क्षणां प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सलां पटहञ्चारु सर्वाङ्गी पीड्यसेते शुभस्तनीं चिरस्य रमणं लब्ध्वा अरिष्वज्येव भामिनीं काचिद्वंशं परिष्वज्य सुप्ता कमललोचना रः प्रियतमं गृह्य सकामेव च कामिनीं विपञ्चीं परिगृह्यान्या नियता नृत्तशालिनीं निद्रावशमनुप्राप्ता सह कान्तेव भामिनीं अन्या कनकसङ्काशैर्मृदुपीनैर्मनोरमैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचनां भुजपार्श्वान्तरस्तेन कक्षगेन कृशोदरीं पणवेन सह निन्द्या सुप्ता मदकृतश्रमां डिण्डिमन् परिगृह्यान्या तदैवासक्तडिण्डिमां प्रसुप्ता तरुणं वत्समुपगुह्येव भामिनीं काचिडाडम्बरं नारी भुजसंयोगपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलसीमपविद्यान्या प्रसुप्ता भाति भामिनीं वसन्ते पुष्पशबला मालेव परिमार्जितां पाणिभ्यां च कुचौका च सुवर्णकलशोपमौ उपगुह्या बला सुप्ता निद्रा बलपराजिताम् अन्या कमलपत्राक्षी पूर्णेन्दुसदृशाननाम् अन्या मालिङ्गशुश्रोणीं प्रसुप्ता मदविह्वलाम् आतोध्यानि विचित्राणि परिष्वज्या परास्त्रियः निपीड्य च कुशैः सुप्ताः कामिन्यः कामुकानि वा तासामेकान्तविन्यस्ते शयनां शयने शुभे ददर्शरूपसम्पन्नामपरां सकपिस्त्रियं मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषितां विभूषयन्तीमिव तत्स्रश्रिया भवनोत्तमं गौरीं कनकवर्णाङ्गीमिष्टामन्तःपुरेश्वरीं कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीं सतां दृष्ट्वा महाबाहुर्भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदाम् हर्षेण महता युक्तो ननन्दहरियूदपः आस्फोटयामास शुचुम्बपुच्छं ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रभृतिं कपीनाम् आस्फोटयामास शुचुम्बपुच्छं ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रभृतिं कपीनाम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे दशमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अवधूय च तां बुद्धिं बभूवावस्थितस्तथा
जगाम चापरां चिन्तां सीतां प्रति महाकपिः अवधूय च तां बुद्धिं बभूवावस्थितस्तदा जगाम चापरां चिन्तां सीतां प्रति महाकपिः न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी न भोक्तुं कर्तुं न पानमुपसेवितुं नान्यन्नरमुपस्थातुं सुराणामपि चेश्वरम् न हि रामसमः कच्चिद्विद्यते त्रिदशेष्वपि अन्येयमिति निश्चित्य पानभूमौ चचारसः क्रीडितेनापराक्लान्ता गीतेन च तदा पराः नृत्येन च पराक्लान्ताः पाणविप्रहतास्तदा मुरजेषु मृदङ्गेषु पीठिकासु च संस्थिताः तदास्तरणमुख्येषु संविष्टाश्चापरास्त्रियः अङ्गनानां सहस्रेण भूषितेन विभूषणैः रूपसल्लापशीलेन युक्तगीतार्धभाषिणां देशकालाभियुक्तेन मुक्तवाक्याभिधायिनां रताभिरतसंसुप्तं ददर्श हरियूदपः तासां मध्ये महाबाहुः सुसुभे राक्षसेश्वरः गोष्ठे महति मुख्यानां गवां मध्ये यदा वृषः स राक्षसेन्द्रः सुसुभे ताभिः परिवृतः स्वयं करेणुभिर्यदारण्ये परिकीर्णो महाद्विषः सर्वकामैरुपेताञ्च बाणभूमिं महात्मनः ददर्श हरिशार्दूलस्तस्य रक्षपतेर्गृहे मृगाणां महिषाणां च वराहाणां च भागशः तत्र न्यस्तानि मांसानि पानभूमौ ददर्शसः पौक्ष्मेषु च विशालेषु भाजनेष्वर्धभक्षितान् ददर्श हरिशार्दूलो मयूरान् कुक्कुटांस्तदा वराहवार्ध्रानसकान् ददिसौ वच्चलायुतान् शल्यान् मृगमयूरांश्च अनुमानन् ववैक्षताम् क्रकरान् विविधान् सिद्धां च कोरानर्धभक्षितान् महिषानेकशल्यांश्च भागां चागां च कृतनिष्ठितान् लेह्यानुच्चावचान् पेयान् भोज्यानि विविधानि च तदाम्ललवणोत्तंसैर्विविधैरागषाढवैः हारनूपुरकेयूरैरपविद्धैर्महाधनैः पाणभाजनविक्षिप्तैः फलैश्च विविधैरपि कृतपुष्पोपहाराभूरधिकं पुष्यति श्रियं तत्र तत्र च विन्यस्तैः सुश्लिष्टैः शयनासनैः पानभूमिर्विना वह्निं प्रदीप्तेवोपलक्ष्यते बहुप्रकारैर्विविधैर्वरसंस्कारसंस्कृतैः मांसैः कुशलसंयुक्तैः पानभूमिगतैः पृथक् दिव्या प्रसन्ना विविधाः सूराकृतसुरा अपि शर्करासवमाद्वीकपुष्पासवफलासवाः वाससूर्णैश्च विविधैर्दुष्टास्तैस्तैः पृथक् पृथक् सन्तता सुशुभे भूमिर्माल्यैश्च बहुसंस्थितैः हिरण्मयैश्च विविधैर्भाजनैः स्फाटिकैरपि जाम्बूनदमयैश्चान्यैः करकैरभिसंवृता राजतेषु च कुम्भेषु जाम्बूनदमयेषु च पानश्रेष्ठं तदा भूरिकपिस्तत्र ददर्शः सोपश्यच्चातकुम्भानि सीधोर्मणिमयानि च
राजतानि च पूर्णानि भाजनानि महाकपिः क्वचिदद्दावशेषाणि क्वचित् पीतानि सर्वशः क्वचिन्नैव प्रपीतानि पानानि स ददर्शः क्वचिद् भक्ष्यां च विविधान् क्वचित् पानानि भागशः क्वचिदन्नावशेषाणि पश्यन् वै विचचारः क्वचित् प्रभिन्नैः करकैः क्वचिदालोलितैर्घटैः क्वचित् सम्पृक्तमाल्यानि मूलानि च फलानि च शयनान्यत्र नारीणां शुभ्राणि बहुधा पुनः परस्परं समाश्लिष्य काश्चित् सुप्ता वराङ्गनाः काश्चिच्च वस्त्रमन्यस्याः स्वपन्त्या परिधाय च आहृत्य चाबलाः सुप्ताः निद्राबलपराजिताः तासामुच्छ्वासवातेन वस्त्रं माल्याञ्च गात्रजम् नात्यद्दं स्पन्दते चित्रं प्राप्य मन्दमिवानिलं चन्दनस्य च शीतस्य मधुरसस्य च विविधस्य च माल्यस्य धूपस्य विविधस्य च बहुधा मारुतस्तत्र गन्धं विविधमुद्वहन् रसाणां चन्दनानां च धूपानां चैव मूर्च्छितः प्रभवौ सुरविर्गन्धो विमाने पुष्पके तदा श्यामावदातास्तत्रान्याः काश्चित् कृष्णावराङ्गनाः काश्चित् काञ्चनवर्णाङ्ग्यः प्रमदा राक्षसालये तासान्निद्रावशत्वाच्च मदनेन च मूर्छितं पद्मिनीनां प्रसुप्तानां रूपमासीद्यदैव हि एवं सर्वमशेषेण रावणान्तःपुरं कपिः ददर्श सुमहातेजा न ददर्श च जानकीं निरीक्षमाणश्च तदा तास्त्रियः स महाकपिः जगाम महतीं चिन्तां धर्मसाध्वसशङ्कितः परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् यदं खलु ममात्यद्धं धर्मलोपं करिष्यति न हि मे परदाराणां दृष्टिर्विषयवर्तिनी अयं चात्र मया दृष्टः परदारपरिग्रहः तस्य प्रादुरभुच्चिन्ता पुनरन्या मनस्विनः निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनीं कामं दृष्टा मया सर्वा विश्वस्ता रावणस्त्रियः न हि मे मनसः किञ्चिद्वैकृत्यमुपपद्यते मनो हि हेतुः सर्वेषामिन्द्रियाणां प्रवर्तने शुभाशुभास्वस्थासु तच्च मे सुव्यवस्थितं नान्यत्र हि मया शक्या वैदेही परिमार्गितुं स्त्रियो हि स्त्रीषु दुष्यन्ते सर्वदा परिमार्गणे यस्य सत्यस्य या योनिस्तस्यान्तत्परिमार्ग्यते न शक्या प्रमदा नष्टा मृगीषु परिमार्गितुं तदिदं मार्गितं तावच्छुद्धेन मनसा मया रावणान्तःपुरं सर्वं दृश्यते न च जानकी देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् अवेक्षमाणो हनुमान् नैवापश्यत जानकीं तामपश्यन् कपिस्तत्र पश्यच्चान्या परस्त्रियः अपक्रम्य तदा वीरः प्रध्यातुमुपचक्रमे स भूयस्तु परं श्रीमान् मारुतिर्यत्नमास्थितः आपानभूमिमुत्सृज्य तद्विचेतुं प्रचक्रमे स भूयस्तु परं श्रीमान् मारुतिर्यत्नमास्थितः आपानभूमिमुत्सृज्य तद्विचेतुं प्रचक्रमे। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 11 सर्गः।
आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्थाय दुःखक्षयकरो भव सतस्य मध्ये भवनस्य मारुतिर्लता गृहां चित्रगुहान् निशागृहान् जगाम सीतां प्रतिदर्शनोत्सुको न चैव तां पश्यति चारुदर्शनाम् सतस्य मध्ये भवनस्य मारुतिर्लता गृहां चित्रगृहान् निशागृहान् जगाम सीतां प्रतिदर्शनोत्सुको न चैव तां पश्यति चारुदर्शनाम् स चिन्तयामास ततो महाकपिः प्रियामपश्यन् रघुनन्दनस्य तां ध्रुवं हि सीता म्रियते यदा न मे विचिन्वतो दर्शनमेति मैथिलीं सा राक्षसाणां प्रवरेण जानकी स्वशीलसंरक्षणतत्परा सती अनेन नूनं प्रतिदुष्टकर्मणा हता भवेदार्यपदे परे स्थिता विरूपरूपा विकृता विवक्षसो महानना दीर्घविरूपदर्शनाः समीक्ष्य सा राक्षसराजयोषितो भयाद्विनष्टा जनकेश्वरात्मजा सीतामादृष्ट्वा ह्यनवाप्य पौरुषं विहृत्य कालं सह वानरैश्चिरं नमेष्टि सुग्रीवसमीपगागतिः सुतीक्ष्णदण्डो बलवां च वानरः दृष्टमन्तःपुरं सर्वं दृष्टा रावणयोषितः न सीता दुष्यसे साध्वीवृदा जातो मम श्रमः किन्नु मां वानराः सर्वे गतं वक्ष्यन्ति सङ्गताः गत्वा तत्तत्त्वया वीर किं कृतं तद्वदस्व नः अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां ध्रुवं प्रायमुपैष्यन्ति कालस्य वितिवर्तने किं वा वक्ष्यति वृद्धश्च जाम्बवानङ्गदश्च सः गतं पारं समुद्रस्य वानराश्च समागताः अनिर्वेदश्रियो मूलमनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वाद्देषु प्रवर्तकः करोति सफलं जन्तोः कर्म यत्तत्करोति सः तस्मादनिर्वेदकृतं यत्नं चेष्टेऽहमुत्तमम् भूयस्तावद्विचेष्यामि देशान् रावणपालितान् आपानशाला विजितास्तदा पुष्पगृहाणि च चित्रशालाश्च विचिता भूय क्रीडागृहाणि च निष्कुडान्तररद्याश्च विमानानि च सर्वशः इति सञ्चित्य भूयोऽपि विचेतुमुपचक्रमे भूमिगृहां चैत्यगृहान् गृहाति गृहकानपि उत्पतन्निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः अपावृण्वश्च द्वाराणि कपाटान्यवघाटयन् प्रविशन्निष्पितंश्चापि प्रपतन्नुत्पतन्नपि सर्वमप्यवकाशं स विचचार महाकपिः चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते रावणान्तःपुरे तस्मिन् यं कपिर्न जगामसः प्राकारान्तररद्याश्च वेदिकाश्चैत्यसंश्रयाः दीर्घिका पुष्करिण्यश्च सर्वं तेनावलोकितं राक्षस्यो विविधाकारा विरूपा विकृतास्तदा दृष्टा हनुमता तत्र नतुता जनकात्मजा रूपेण प्रतिमा लोके वरा विद्याधरस्त्रियः दृष्टा हनुमता तत्र नतु राघवनन्दिनीं नागकन्यावरारोहाः पूर्णचन्द्रनिभाननाः दृष्टा हनुमता तत्र नतु सीता सुमध्यमां प्रमद्य राक्षसेन्द्रेण नागकन्याबलाद्धृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनीं सोपश्यंस्तां महाबाहुः पश्यंश्चान्या वरस्त्रियः
विशसादमुहुर्धीमान् हनुमान् मारुतात्मजः उद्योगं वानरेन्द्राणां प्लवनं सागरस्य च व्यद्दं वीक्षा व्यद्दं वीक्ष्यानिलसुतस्यन्तां पुनरूपागमतु अवतीर्य विघानाश्च हनुमान् मारुतात्मजः चिन्तामुपजगामादशोकोपहतचेतनः अवतीर्य विघानाश्च हनुमान् मारुतात्मजः चिन्तामुपजगामादशोकोपहतचेतनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 12 सर्गः। आपदमपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। विमानात्तु सुसंक्रम्य प्राकारं हरिपुङ्गवः हनुमान् वेगवानासीद्यदा विद्युद्घनान्तरे सम्परिक्रम्य हनुमान् रावणस्य निवेशनात् अदृष्ट्वा जानकीं सीतामब्रवीत् वचनं कपिः भूयिष्ठं लोलितालङ्का रामस्य चरिता प्रियम् न हि पश्यामि वैदेहीं सीतां सर्वाङ्गशोभनां पल्वलानि तटाकानि सरांसि सरितस्तदा नद्योऽनुपवनां ताश्च दुर्गाश्च धरणीधराः लोलिता वसुधा सर्वा न तु पश्यामि जानकीम् इह सम्पातिना सीता रावणस्य निवेशने आख्याता गृध्रराजेन न च पश्यामि तामहम् किन्नु सीतादवैदेही मैथिली जनकात्मजा उपतिष्ठेत विवसा रावणं दुष्टचारिणं क्षिप्रमुत्पततो मन्ये सीतामादाय रक्षसः बिभ्यतो रामबाणानामन्तरा पतिता भवेत् अथवा ह्रियमाणायाः पतिसिद्धनिषेविते मन्ये पतितभार्याया हृदयं प्रेक्ष्य सागरं रावणस्योरुवेगेन भुजाभ्यां पीडितेन च तया मन्ये विशालक्ष्या त्यक्तं जीवितमार्यया उपर्युपरि वा नूनं सागरं क्रमतस्तदा विवेष्टमाना पतिता समुद्रे जनकात्मजा अहो क्षुद्रेण वानेन रक्षन्ति शीलमात्मनः अबन्धुर्भक्षिता सीता रावणेन तपस्विनीम् अथवा राक्षसेन्द्रस्य पत्नी वीरचिते क्षणाम् अदुष्टा दुष्टभावाभिर्भक्षिता सा भविष्यति सम्पूर्णचन्द्रप्रतिमं पद्मपत्रनिवेक्षणम् रामस्य ध्यायति वक्त्रं पञ्चत्वं कृपणागता आरामलक्ष्मणेत्येवं योयाम् अयोध्या चेति मैथिलीं विलप्य बहुवैदेहीन्यस्तदेहा भविष्यति अथवा निहिता मन्ये रावणस्य निवेशने नूनं लाटप्यते सीता पञ्चरस्तेव चारिका जनकस्य सुता सीता रामपत्नी सुमध्यमा कथमुत्पलपत्राक्षी रावणस्य वशं व्रजेत् विनष्टा वा प्रनष्टा वा मृता वा जनकात्मजा रामस्य प्रियभार्यस्य न निवेदयितुं क्षयम् रामस्य प्रियभार्यस्य न निवेदयितुं क्षमम् निवेद्यमाने दोषस्यादनिवेदने कथन्नु खलु कर्तव्यं विषमं प्रतिभाति मे अस्मिन्नेवं गते कार्ये प्राप्तकालं क्षमं च किं भवेदिति मतं भूयो हनुमान् प्रविचारयन् इति सीतामादृष्ट्वाहं वानरेन्द्रपुरीमितः गमिष्यामि ततः को मे पुरुषार्थो भविष्यति ममेदं लङ्घनं व्यर्थं सागरस्य भविष्यति प्रवेशश्चैव लङ्काया राक्षसानां च दर्शनं
किं मां वक्ष्यति सुग्रीवो हरयो वा समागताः किष्किन्धां समनुप्राप्तं तौ वा दशरथात्मजौ गत्वा तु यदि काकुत्स्थं वक्ष्यामि परमप्रियं न दृष्टेति मया सीता ततस्त्यक्षति जीवितं परुषं दारुणं क्रूरं तीक्ष्णमिन्द्रियतापनं सीतानिमित्तं दुर्वाक्यं श्रुत्वा स न भविष्यति तन्तुकृच्छ्रगतं दृष्ट्वा पञ्चन्त्वगतमानसं वृषानुरक्तो मेधावी न भविष्यति लक्ष्मणः विनष्टौ भ्रातरौ श्रुत्वा भरतोऽपि मरिष्यति भरतं च मृतं दृष्ट्वा शत्रुघ्नो न भविष्यति पुत्रान् मृतान् समीक्ष्याद न भविष्यन्ति मातरः कौसल्या च सुमित्रा च कैकेयी च न संशयः कृतज्ञः सत्यसन्धश्च सुग्रीवप्लवगाधिपः रामं तदा गतं दृष्ट्वा ततत्क्षत्यति जीवितं दुर्मना विदिता दीना निरानन्दा तपस्विनी पीडिता भर्तृशोकेन रुमात्यक्षति जीवितं वालिजेन तु दुःखेन पीडिता शोककर्षिता पञ्चत्वं च गते राज्ञि तारापि न भविष्यति माता पित्रोर्विनाशेन सुग्रीवव्यसनेन च कुमारोऽप्यङ्गदः कस्मात् धारयिष्यति जीवितं भर्तृजेन तु दुःखेन ह्यभिभूता वनौकसः शिरांश विहनिष्यन्ति तलैर्मुष्टिभिरेव च सान्त्वेनानुप्रदानेन मानेन च यशस्विना ललिता कपिराजेन प्राणां त्यक्षन्ति वानराः न वनेषु न शैलेषु न निरोधेषु वा पुनः क्रीडामनुभविष्यन्ति समेत्य कपिकुञ्जराः सपुत्रधारा सामात्या भर्तृव्यसनपीडिताः शैलाग्रेभ्यः प्रतिष्यन्ति समेत्य विषमेषु च विषमद्बन्धनं वापि प्रवेशं ज्वलनस्य वा उपवासमदोषस्तं प्रचरिष्यन्ति वानराः घोरमारोदनं मन्ये गते मयि भविष्यति यक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसां सोऽहन्नैव गमिष्यामि किष्किन्धान्नगरीमितः न च शक्याम्यहं द्रष्टुं सुग्रीवं मैथिलीं विना मय्यगच्छति हे हस्ते धर्मात्मानौ महारथौ आशयातौ धरिष्येते वानराश्च मनस्विनः अस्तादानो मुखादानो नियतो वृक्षमूलिकः वानप्रस्थो भविष्यामि हृद्दृष्ट्वा जनकात्मजां सागरानुपजे देशे बहुमूलफलोदके चिन्तां कृत्वा प्रवेक्ष्यामि समिद्धमरणीसुतम् उपविष्टस्य वा सम्यग्लिङ्गिनीं साधयिष्यतः शरीरं भक्षयिष्यन्ति वायसा स्यापदानि च इदं महर्षिभिर्दृष्टं निर्यानमिति मे मतिः सम्यगापप्रवेक्ष्यामि न चेत् पश्यामि जानकीं सुजातमूला सुभगा कीर्तिमाला यशस्विनी प्रभग्ना चिररात्रियं मम सीतामपश्यतः तापसो वा भविष्यामि नियतो वृक्षमूलिकः नेतप्रतिगमिष्यामि तामदृष्ट्वासि ते क्षणां यदि प्रतिगच्छामि सीतामनधिगम्यताम् अङ्गदः सहतैः सर्वैर्वानरैर्न भविष्यति विनाशे बहवो दोषा जीवन् भद्राणि पश्यति तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवितसङ्गमः एवं बहुविधं दुःखं मनसा धारयन् मुहुः नाद्यगच्छत्तदा पारं शोकस्य कपिकुञ्जरः रावणं वा वदिष्यामि दशग्रीवं महाबलं
काममस्तु हृता सीता प्रत्याचीर्णं भविष्यति अदवैनं समुक्षिप्य उपर्युपरि सागरम् रामायोपहरिष्यामि पशुं पशुपतेरिव इति चिन्तां समापन्नः सीतामनधिगम्यतां ध्यानशोकपरीतात्मा चिन्तयामास वानरः यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः सम्पाति वचनाच्चापि रामं यद्यानयाम्यहम् अपश्यन् राघवो भार्यां निर्दहे सर्ववानरान् यहैव नियताहारो वस्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः अशोकवनिका चेयं दृश्यते या महाद्रुमाम् इमामधिगमिष्यामि न हीयं विजिता मया वसून् रुद्रां सदादित्यानस्विनौ मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः जित्वा तु राक्षसा सर्वान् इक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय यदा सिद्धिं तपस्विनीं समूहोर्तमिवध्यात्वा चिन्तावगदितेन्द्रियः उदतिष्ठन्नः तेजा हनुमान् मारुतात्मजः नमोऽस्तु रामाय सलक्ष्मणाय दैव्ये च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमालिनेभ्यो मानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः सतेभ्यस्तु नमस्कृत्वा सुग्रीवाय च मारुतिः दिशः सर्वाः समालोक्य यशोकवनिकां प्रति स गत्वा मनसा पूर्वमशोकवनिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः ध्रुवं तु रक्षो बहुला भविष्यति वनाकुला अशोकवनिका चिन्त्या सर्वसंस्कारसंस्कृता रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान् भगवानपि सर्वात्मा नातिक्षोभं प्रभाति वै संक्षिप्तोऽयं मयात्मा च रामाद्ये रावणस्य च सिद्धिं मे संविधास्यन्ति देवाः सर्षिगणास्तिह भस्मा स्वयंभूर्भगवान् देवाश्चैव दिशन्तु मे सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रभृतो वरुणपाशहस्तश्च सोमादित्यौ तदैव च अश्विनौ च महात्मानौ मरुतः सर्व एव च सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्ये ह्यदृष्टापदिगोचराः तदुन्नसं पाण्डुरदन्तमव्रणम् शुचिस्मितं पद्मपलासलोचनं दक्ष्वेतदार्यावदनं कदान्वहं प्रसन्नदाराधिपतुल्यदर्शनं क्षुद्रेण पापेन नृशंसकर्मणा सुदारुणालङ्कृतवेषधारिणा बलाभिभूता ह्यबला तपस्विनी कदन्नु मे दृष्टिपदेत्यसा भवेत् क्षुद्रेण पापेन नृशंसकर्मणा सुदारुणालङ्कृतवेषधारिणा बलाभिभूता ह्यबला तपस्विनी कदन्नु मे दृष्टिपतेत्यसा भवेत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे त्रयोदशः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्थाय दुःखक्षयकरो भव समुहूर्तमिवाध्यात्वा मनसा चाधिगम्यताम् अवप्लुतो महातेजाः प्राकारं तस्य वेश्मनः समुहूर्तमिवाध्यात्वा मनसा चाधिगम्यताम् अवप्लुतो महातेजाः प्राकारं तस्य वेश्मनः
न तु संहृष्टसर्वाङ्गः प्राकारस्थो महाकपिः पुष्पिताग्रान् वसन्तादौ ददर्श विविधान् द्रुमान् सालानशोकान् भव्यां च चम्पकां च सुपुष्पितान् उद्दालकान्नागवृक्षां च ताम् उद्दालकान्नागवृक्षां चूतान् कपिमुखानपि अदाम्रवनसञ्चन्नां लताशतसमावृतां जामुक्त इव राराचः पुप्लुवे वृक्षवाटिकां सप्रविश्य विचित्रान्तां विहगैरविनादितां राजतैः काञ्चनैश्चैव पादपैः सर्वतो वृतां विहगैर्मृगसङ्गैश्च विचित्रां चित्रकाननाम् उदितादित्यसङ्काशां ददर्श हनुमान् कपिः ऋतान्नानाविविधैर्वृक्षैः पुष्पोपगपलोपगैः कोकिलैर्भृङ्गराजैश्च मत्तैर्नित्यनिषेवितां प्रहृष्टमनुजे काले मृगपक्षिसमाकुले मत्तबर्हिणसङ्गुष्टां नानाद्विजगणायुतां मार्गमाणो वरारोहां राजपुत्रीमनिन्दितां सुखप्रसुप्तान् विहगान् बोधयामास वानरः उत्पतद्भिर्द्विजगणैः पक्षैः सालाः समाहताः अनेकवर्णा विविधा मुमुचुः पुष्पवृष्टयः पुष्पावकीर्णः सुशुभे हनुमान् मारुतात्मजः अशोकवनिका मध्ये यदा पुष्पमयो गिरिः दिशः सर्वा प्रदावन्तं वृक्षषण्डगतं कपिं दृष्ट्वा सर्वाणि भूतानि वसन्त इति मे निरे वृक्षेभ्यः पतितैः पुष्पैरवकीर्णा पृथग्विधैः रराजवसुधा तत्र प्रमदेव विभूषिता तरस्विना ते तरवस्तरसाभिप्रकम्पिताः कुसुमानि विचित्राणि ससृज कपिना तदा निर्धूतपत्रशिखराः शीर्णपुष्पफलाद्रुमाः निक्षिप्तवस्त्राभरणा धूर्ता इव पराजिताः अणुमता वेगवता कम्पितास्तेन गोत्तमाः पुष्पपर्णफलान्यासु मुमुषु पुष्पशालिनः विहङ्गसङ्गैर्हीनास्ते स्कन्दमात्राश्रया ध्रुवाः बभूवुरघमाः सर्वे मारुतेनेव निर्धुताः निर्धूतकेशी युवतिर्यदा मृदितवर्णका निष्पीतसुबदन्तोष्ठीनखैर्दन्तैश्च वीक्षतां तदा लाङ्गुलहस्तैश्च चरणाभ्यां च मर्दितां बभूवाशोकवनिका प्रभग्नवरपादपां महालतानां दामानि व्यदमत्तरसा कपिः यदा प्राहृषि विद्यस्य मेघजालानि मारुतः स तत्र मणिभूमेश्च राधतेश्च मनोरमाः तदा काञ्चनभूमेश्च ददर्श विचरन् कपिः वापेश्च विविधाकाराः पूर्णाः परमवारिणां महार्हैर्मणिसोपानैरुपपन्नास्ततस्ततः मुक्ता प्रवालसिकताः स्फाटिकान्तरकुट्टिमाः काञ्चनैस्तरुभिश्चत्रैस्तैरजैरुपशोभिताः चक्रावाकोपपूजिताः नत्योहरुतसङ्गुष्टा हंससारसनादिताः दीर्घाभिर्ध्रुमयुक्ताभिः सरद्भिश्च समन्ततः अमृतोपमतोयाभिः शिवाभिरुपसंस्कृताः लताशतैरवतताः सन्तानकुसुमावृताः नानागुल्मावृतघनाः करवीरकृतान्तराः सतोऽम्बुधरसङ्काशं प्रवृद्धशिखरं गिरिं विचित्रकूटं कूटैश्च सर्वतः परिवारितं
शिलागृहैरवततं नानावृक्षैः समाकुलं ददर्श हरिशार्दूलो रम्यं जगति पर्वतं ददर्श च नगात्तस्मान्नदीन्निपतितां कपिः अङ्कादिवसमुत्पत्य प्रियस्य पतितां प्रियां जले निपतिताग्रैश्च पादपैरुपशोभितां वार्यमाणाविवक्रुद्धां प्रमदां प्रियबन्धुभिः पुनरावृत्ततो याञ्च ददर्श स महाकपिः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थितां तस्या दूराच्च पद्मिन्यो नानाद्विजगणायुताः ददर्श हरिशार्दूलो हनुमान् मारुतात्मजः कृत्रिमां दीर्घिकाञ्चापि पूर्णानां सीतेन वारिणां मणिप्रवरसोपानां मुक्तासिकतशोभितां विविधैर्मुगसङ्गैश्च विचित्रां चित्रकाननां प्रासादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणां काननैः कृत्रिमैश्चापि सर्वतः समलङ्कृताम् ये केचित्पादपास्तत्र पुष्पोपगपलोपगाः सच्चत्राः सवितर्दीकाः सर्वे सौवर्णवेदिकाः लताप्रतानैर्बहुभिः पर्णैश्च बहुभिर्वृतां काञ्चनीं शिंसुपामेकां ददर्श हनुमान् कपिः वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः सोपश्यद्भूमिभागां च गर्तप्रस्रवणानि च सुवर्णवृक्षानपरां ददर्श सिकिसन्निभां तेषां द्रुमाणां प्रभया मेरोरिव दिवाकरः अमन्यत तदा वीरः काञ्चनोऽस्मीति वानरः तां काञ्चनैस्तरुगणैः मारुतेन च बीजितां किङ्किणी च तनिर्घोषां दृष्ट्वा विस्मयमागमत् सपुष्पिताग्रां रुचिरां तरुणाङ्कुरपल्लवां तामारुह्य महाबाहुः शिंसुपां पर्णसंवृताम् इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसां यतश्चेतश्च दुःखार्तां सम्पतन्तीं यदुच्छयाम् अशोकवनिका चेयं दृढं रम्या दुरात्मनः चम्पकैश्चन्दनैश्चापि वकुलैश्च विभूषितां इयं च नलिनी रम्या द्विजसङ्गनिषेविता इमां सा राममहिषी द्रुममेष्यति जानकीं सा राममहिषी राघवस्य प्रिया सती वनसञ्चारकुशला द्रुममेष्यति जानकीम् अथवा मृगशावाक्षी वनस्यास्य विचक्षणां वनमेष्यति सार्येह रामचिन्तानुकर्षितां रामशोकाभिसन्तप्ता सा देवी वामलोचनां वनवासे रता नित्यामेष्यते वनचारिणीं वनेचराणां सततं नूनं स्पृहयते पुरा रामस्य दयिता भार्या जनकस्य सुता सती सन्ध्याकालमनास्यामा द्रुममेष्यति जानकीं नदीं चैमां शिवजलां सन्ध्याद्देवरवर्णिनीं तस्याश्चाप्यनुरूपेयमशोकवनिका शुभाया पार्थिवेन्द्रस्य पत्नी रामस्य सम्मताम् यदि जीवति सा देवी ताराधिपनिबाननाम् आगमिष्यति सावस्यमिमां शिवजलां नदीम् आगमिष्यति सावस्यमिमां शिवजलां नदीम् एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम् अवेक्षमाणश्च ददर्श सर्वं सुपुष्पिते पर्णगले निलीनः एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम्
अवेक्षमाणश्च ददर्श सर्वं सुपुष्पिते पर्णगले निलीनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुर्दशः सर्गः। आपदामहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। सवीक्षमाणस्तत्रस्तो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीं सर्वां तामन्ववैक्षत। सवीक्षमाणस्तत्रस्तो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीं सर्वां तामन्ववैक्षत। सन्तानकलताभिश्च पादपैरुपशोभितां दिव्यगन्धरसोपेतां सर्वतः समलङ्कृतां तां सनन्दनसङ्काशा मृगपक्षिभिरावृतां हर्म्यप्रासादसम्बादां कोकिलाकुलनिस्वनां काञ्चनोत्पलपद्माभिर्वापीभिरुपशोभितां बह्वासनकुतोपेतां बहुभूमिगृहायुतां सर्वत्र कुसुमैरम्यां फलवद्भिश्च पादपैः पुष्पितानामशोकानां श्रिया सूर्योदयप्रभां प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षतां निष्पत्रशाखां विहगैक्रियमाणामिवासकृतो विनिष्पतद्भिश्शतशस्त्रैः पुष्पावतंसकैः आमूलपुष्पनिशितैरशोकैः शोकनाशनैः पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीं कर्णिकारैः कुसुमितैः किंसुकैश्च सुपुष्पितैः सदेशप्रभया तेषां प्रदीप्त इव सर्वतः पुन्नागा सप्तपर्णाश्च चम्पकोद्दालकास्तदा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः शोभन्ते स्म सुपुष्पिताः शातकुम्भनिवा केचिदग्निशिखोपमाः नीलाञ्जननिवा केचित् तत्राशोकासहस्रशः नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतं द्वितीयमिव चाकाशं पुष्पज्योतिर्गणायुतं पुष्परत्नशतैश्चित्रं पञ्चमं सागरं यथा सर्वत्र पुष्पैर्निशितं पादपैर्मधुगन्धिभिः नानानि नादैरुद्यानं रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहं पुण्यगन्धं मनोरमं शैलेन्द्रविभगान्धाढ्यं द्वितीयं गन्धमादनम् अशोकवनिकायां तु तस्यां वानरपुङ्गवः सददर्शा विदूरस्थं चैत्यप्रासादमुच्छ्रितं मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डुरं प्रवालकुतसोपानं तप्तकाञ्चनवेदिकं मुष्णन्तमिव चक्षुं सिद्ध्योतमानमिव श्रिया विमलं प्रासुभावत्या दुल्लिकन्तमिवाम्बरं ततो मलिनसंवीतां राक्षसेभिः समावृताम् उपवासकृशां दीनां निःश्वसन्तीं पुनः पुनः तदर्श शुक्लपक्षादौ चन्द्ररेखामिवामलां मन्दं प्रख्यायमानेन रूपेण रुचिरप्रभां पिनद्दां धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीतां क्लिष्टोणोत्तमवाससाम् सपङ्कामनलङ्कारां विपद्मामिव पद्मिनीं पीडितां दुःखसन्तप्तां परिम्लानां तपस्विनीं ग्रहेणाङ्गरकेनैव पीडितामिव रोहिणीम् अस्रपूर्णमुखीं दीनां कृशामनशनेन च
शोकध्यानपरां दीनां नित्यं दुःखपरायणां प्रियञ्जनमपश्यन्तीं पश्यन्तीं राक्षसीगणं स्वगणेन मृगीं हीनां स्वगणाभिवृतामिव नीलनागाभयावेन्या जगनं गतयैकया नीलया नेरदापाये वनराज्यामहीमिव सुखार्हां दुःखसन्तप्तां व्यसनानामकोविदां तां समीक्ष विशालाक्षीमधिकं मलिनां कृशां तर्कयामास शीतेति कारणैरुपपादिभिः क्रियमाणा तदा तेन रक्षसा कामरूपिणां यदा रूपा हि दृष्टा वै तदा रूपेयमङ्गनां पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां कुर्वन्तीं प्रभया देवीं सर्वावितिमिरादिशः तान्नीलकण्ठीं बिम्बोष्टीं सुमद्यां सुप्रतिष्ठितां सीतां पद्मपलाशाक्षीं मन्मदस्य रतिं यदा इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनां नियतामिव तापसीं निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव शोकजालेन महता विततेन न राजतीं संसक्तां धूमजालेन सिकामिव युभावसोः तां श्रुतिमिव सन्दिग्धामृद्धिं निपतितामिव विहतामिव च श्रद्धामाशां प्रतिहतामिव सोपसर्गां यदा सिद्धिं बुद्धिं सकलुषामिव अभूतेनापवादेन कीर्त्यन्निपतितामिव रामोपरोधव्यदितां रक्षोहरणकर्षिताम् अबलां मृगशवाक्षीं वीक्षमाणां ततस्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्त्राक्षिपक्ष्मणां वदनेन प्रसन्नेन निःश्वसन्तीं पुनः पुनः मलपङ्कधरां दीनां मण्डनार्हाममण्डितां प्रभान्नक्षत्रराजस्य कालमेघैरिवावृतां तस्य सन्दिदेहे बुद्धिर्मुहुः सीतां निरीक्ष्यतु आम्नाया नामयोगेन विद्यां प्रसितिलामिव दुःखेन बुबुधे सीतां हनुमाननलङ्कृतां संस्कारेण यदा हीनां वाचमर्दान्तरं गतां तां समीक्ष विशालाक्षीं राजपुत्रीमनिन्दितां तर्कयामास सीतेति कारणैरुपपादिभिः वैदेह्यायानि चाङ्गेषु तदा रामोन्वकीर्तयत् तान्याभरणजालानि चाकाशोभिन्यलक्षयत् सुकृतौ कर्णवेष्टौ च स्वदंष्टौ च सुसंस्थितौ स्वदंष्टौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरयुक्तत्वात् तदा संस्थानवन्ति च तान्येवैतानि मन्येऽहं यानि रामोन्वकीर्तयतु तत्र यान्यवहीनानि तान्यहं लोपलक्षये यन्यस्यानावहीनानि तानीमानि न संशयः पीतं कनकपट्टाभं सस्तं तद्वसनं शुभम् उत्तरीयन्नगासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि च मुख्यानि दृष्टानि धरणीतले अनयैवापविद्धानि स्वनवन्ति महान्ति च इदं चिरगृहीतद्वाद्वसनं क्लिष्टवत्तरं तदापि नूनं तद्वर्णं तदा श्रीमध्यते तरतु इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रष्टापि सती यास्य मनसो न प्रणश्यति इयं सा यत्कृते रामच्युतद्भिः परितप्यते कारुण्येनानुशंस्येन शोकेन मदनेन च
स्त्रीप्रनष्टेति कारुण्यादाश्रितेत्यानुशंस्यतः पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्या देव्या यदा रूपमङ्गपत्यन्तसौष्ठवम् रामस्य च यदा रूपं तस्येय वसिते क्षणाम् अस्या देव्या मनस्तस्मिंस्तस्य चास्यां प्रतिष्ठितं तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति दुष्करं कृतवान् रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहं न शोके नावसीदति दुष्करं कुरुते रामो ययिमां मत्तकासिनीं विना सीतां महाबाहुर्मुहूर्तमपि जीवति एवं सीतां तदा दृष्ट्वा हृष्टपवनसम्भवः जगाम मनसा रामं प्रशंस्य शतं प्रभुम् एवं सीतां तदा दृष्ट्वा हृष्टपवनसम्भवः जगाम मनसा रामं प्रशंस्य शतं प्रभुम् जगाम मनसा रामं प्रशंस्य शतं प्रभुम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चदशः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्थाय दुःखक्षयकरो भवाम् प्रशस्यतु प्रशस्तव्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चित्तापरो भवतु प्रशस्यतु प्रशस्तव्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्तापरो भवतु समुहूर्तमिवद्यात्मा बाष्पपर्याकुलेक्षणः सीतामाश्रित्य तेजस्वी हनुमान् विललापः मन्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः नात्यद्दं क्षुभ्यते देवी गङ्गेव जलदागमीं तुल्यशीलवयो वृत्तां तुल्याभिजनलक्षणां राघवोर्हति वैदेहीं तं चेयमसिते क्षणां तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियं जगाम मनसा रामं वचनं चेदमब्रवीत् अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः रावणप्रतिमो वीर्ये कबन्धश्च निपातितः विरादश्च हतः संख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः 14,000 रक्षसां भीमकर्मणां निहतानि जनस्ताने शरैरग्निशिखोपमैः करश्च निहतः संख्ये त्रिशिराश्च निपातितः दूषणश्च महातेजा रामेण विदितात्मनाम् ऐश्वर्यं वानराणां च दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकसत्कृतम् सागरश्च मया क्लान्तः श्रीमान्नदनदीपतिः अस्या हेतोर्विशालाक्ष्याः पुरी चेयन्निरीक्षिता यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् अस्या कृते जगच्चापि युक्तमित्येव मे मतिः राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजां त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम् इयं सा धर्मशीलस्य मैथिलस्य महात्मनः सुता जनकराजस्य सीता भर्तृदृढौ रताम् उत्थिता मेदिनीं वित्त्वा क्षेत्रे हलमुकक्ष्यते पद्मरेणुनिवैकीर्णा सुवैकेदारपांशुभिः विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः
स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः इयं सा दयिता भार्या राक्षसी वशमागता सर्वान् भोगान् परित्यज्य बलात्कृताम् अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनं सन्तुष्टा फलमूलेन भर्तृशुश्रूषणे रता या परां भजते प्रीतिं वनेऽपि भवने यतां सेयं कनकवर्णाङ्गी नित्यं सुस्मितभाषिणीं सहते यातनामेतामनर्दानामभागिनीं यान्तु शीलसम्पन्नां द्रष्टुमर्हति राघवः रावणेन प्रमदितां प्रपामिव पिपासितः अस्या नूनं पुनर्लाभाद् राघवप्रीतिमेष्यति राजा राज्यात् परिभ्रष्टः पुनः प्राप्येव मेदिनीं कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयत्यात्मनो देहं तस्समागमकाङ्क्षिणीं नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमान् एकस्थहृदया नूनं राममेवानुपश्यति भर्ता नाम परन्नार्या भूषणं भूषणादपि येषा विरहिता तेन भूषणार्हा न शोभते दुष्करं कुरुते रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहन्न दुःखेनावसीदति इमामसितकेशान्तां शतपत्रनिवेक्षणां सुखार्हां दुःखितां दृष्ट्वा ममापि व्यदितं मनः क्षितिक्षमा पुष्करसन्निवाक्षी या रक्षिता राघवलक्ष्मणाभ्यां सा राक्षसीभिर्विकृते क्षणाभिः संरक्षते सम्प्रति वृक्षमूले इमहतनलिनीव नष्टशोभा व्यसनपरम्परयाति पीड्यमानां सहचररहितेव चक्रवाकी जनकसुता कृपणां दशाप्रपन्नाम् अस्याहि पुष्पावनताग्रशाखाः शोकं दृढं वै जनयन्त्यशोकाः इमव्यपायेन च मन्दरश्मिरभ्युत्थितो नैकसहस्रिरश्मिः इत्येवमद्दङ्कपिरन्ववेक्षसीतेयमित्येव निविष्टबुद्धिः संसित्य तस्मिन्निशसादवृक्षे बलिहरीणामृषभस्तरस्वीम् इत्येवमद्दङ्कपिरन्ववेक्ष्य सीतेयमित्येव निविष्टबुद्धिः संसित्य तस्मिन्निशसादवृक्षे बलिहरीणामृषभस्तरस्वीम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षोडशः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्थाय दुःखक्षयकरो भवाम् एवमेतत्पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरत विश्रब्दं बलं विष्टो प्रवर्धतां लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदये सुप्रतिष्ठितः काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनादो जयतु श्रीरङ्गश्रीश्च वर्धतां स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः गो ब्राह्मणेभ्यः सोमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु यदक्षरं पदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च
न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु श्रीरघुनन्दनपरब्रह्मणे नमः ॐ शान्तिः शान्तिः शान्तिः।